ओम नमो भगवते वासुदेवाय। दशमस्कंधः अथ चतुर्थोऽध्यायः। श्रीशुक उवाच। बहिरन्तःपुरद्वारः सर्वाः पूर्ववदावृताः। ततो बालध्वनिं श्रुत्वा गृहपालाः समुत्थिताः। ते तु तूर्णमुपव्रज्य देवक्या गर्भजन्मतात् आचख्युर्भोजराजाय यदुद्विघ्नः प्रतीक्षते। सतल्पात्तूर्णमुत्थाय कालोऽयमिति बिह्वलः। सूतिगृहमगात्तूर्णं प्रस्खलन्मुक्तमूर्धजः। तमाह भ्रातरं देवि कृपणाकरुणं सति। स्नुषेयं तव कल्याण स्त्रियं माहन्तुमर्हसि। बहवो हिंसिता भ्रातः शिशवः पावकोपमाः। त्वया दैव निसृष्टेन पुत्रिकैका प्रदीयतां। नन्वहं ते ह्यवरजा दीनाहतसुता प्रभो। दातुमर्हसि मन्दाया अङ्गे मां चरमां प्रजां। श्रीशुक उवाच। उपगुह्यात्मजामेवं रुदत्यादीनदीनवत् याचितस्तां विनिर्भर्त्स्य हस्तादाचिच्छिदे खलः। तां गृहीत्वा चरणयोर्जातमात्रां स्वसुःसुताम् अपोथयच्छिलापृष्ठे स्वार्थोन्मूलितसौहृदः। सा तद्धस्तात्समुत्पत्त्य सद्यो देव्यम्बरं गता। अदृश्यतानुजा विष्णोः सायुधाष्टमहाभुजा। दिव्यस्रगम्बरालेप रत्नाभरणभूषिता। धनुःशूलेषु चर्मासि शङ्खचक्रगदाधरा। सिद्धचारणगन्धर्वैः रप्सरः किन्नरोरगैः। उपाहृतोरुबलिभिः स्तूयमानेदमब्रवीत्। किं मया हतया मन्द जातः खलु तवान्तकृत्। यत्र क्व वा पूर्वशत्रुर्मा हिंसीः कृपणान्वृथा। इति प्रभाष्यतं देवी माया भगवती भुवि। बहुनामनिकेतेषु बहुनामा बभूवः। तया भिहितमाकर्ण्य कंसः परमविस्मितः। देवकीं वसुदेवं च विमुच्य प्रसृतो ब्रवीत्। अहो भगिन्यहो भाम मया वां बत पाप्मना। पुरुषाद इवापत्यं बहवो हिंसिताः सुताः। सत्त्वहं त्यक्तकारुण्यस्त्यक्तज्ञातिसुहृत्खलः। कान् लोकान् वै गमिष्यामि ब्रह्महेवमृतः स्वसान्। दैवमप्यनृतं वक्ति न मर्त्या एव केवलं। यद्विश्रम्भादहं पापः स्वसुर्निहतवाञ्छिसून्। मा शोचतं महाभागा वात्मजान् स्वकृतं भुजः। जन्तवो न सदैकत्र दैवाधीनास्तदा सते।
भुवि भौमानि भूतानि यथा यान्त्यपयान्ति च नायमात्मा तथैतेषु विपर्येति यथैव भूः यथानेवं विदो भेदो यत आत्मविपर्ययः देहयोगवियोगौ च संसृतिर्न निवर्तते। तस्मात् भद्रे स्वतनयान् मया व्यापादितानपि मानुषोचयतः सर्वः स्वकृतं विन्दते वशः यावद्धतोऽस्मि हन्तास्मीत् त्यात्मानं मन्यते स्वदृक् तावत्तदभिमान्यज्ञो बाध्यबाधकतामियात्। क्षमध्वं मम दौरात्म्यं साधवो दीनवत्सलाः इत्युक्त्वा श्रुमुखः पादौ श्यालः श्वश्रो रथाग्रहीत् मोचयामास निगडात् विश्रब्धः कन्यका गिरा देवकीं वसुदेवं च दर्शयन्नात्मसौहृदम्। भ्रातुः समनुतप्तस्य क्षान्त्वा रोषं च देवकी व्यसृजद्वसुदेवश्च प्रहस्य तमुवाचः एवमेतन्महाभाग यथा वदसि देहिनाम् अज्ञानप्रभवाहन्धीः स्वपरेति भिदायतः। शोकहर्षभयद्वेष लोभमोहमदान्विताः मिथोघ्नन्तं न पश्यन्ति भावैर्भावं पृथग्दृशः। श्रीशुक उवाच कंस एवं प्रसन्नाभ्यां विशुद्धं प्रतिभासितः देवकी वसुदेवाभ्या मनुज्ञातो विसद्गृहं। तस्यां रात्र्यां व्यतीतायां कंस आहूय मन्त्रिणः तेभ्य आचष्ट तत्सर्वं यदुक्तं योगनिद्रया आकर्ण्य भर्तुर्गदितं तमूचुर्देवशत्रवः देवान् प्रतिकृतामरसा दैतेयानातिकोविदाः। एवं चेत्तर्हि भोजेन्द्र पुरग्रामव्रजादिषु अनिर्दशान्निर्दशांश्च हनिष्यामोऽद्य वैशिशून् किमुद्यमैः करिष्यन्ति देवाः समरभीरवः नित्यमुद्विग्नमनसो जाघोषैर्धनुषस्तव। अस्य तस्ते सरभ्रातैर्हन्यमानाः समन्ततः जिजीविषव उत्सृज्य पलायनपराययुः केचित् प्राञ्जलयो दीना न्यस्तशस्त्रादिवौकशः मुक्तकच्छशिखाः केचिद् भीताः स्म इति वादिनः। न त्वं विस्मृतशस्त्रास्त्रान् विरथान् भयसंवृतान् हंस्यन्यासक्तविमुखान् भग्नचापानयुध्यतः किं क्षेमशूरैर्विबुधैरसंयुगविकथनैः रहोजुषा किं हरिणा शम्भुना वा वनौकसा किमिन्द्रेणाल्पवीर्येण ब्रह्मणा वा तपस्यता। तथापि देवाः सापत्न्यान् नोपेक्ष्या इति मन्महे ततस्तन्मूलखनने
नियुङ्क्ष्वास्माननुव्रतान् यथा मयुङ्गे समुपेक्षितो नृभिर्न शक्यते रूढपदश्चिकित्सितुं यथेन्द्रियग्राम उपेक्षितस्तथा रिपुर्महान् बद्धबलो न चाल्यते। मूलं हि विष्णुर्देवानां यत्र धर्मः सनातनः तस्य च ब्रह्मगो विप्रास्तपो यज्ञाः सदक्षिणाः तस्मात् सर्वात्मना राजन् ब्राह्मणान् ब्रह्मवादिनः तपस्विनो यज्ञशीलान् गाश्च हन्मो हविर्दुघाः विप्रागावश्च वेदाश्च तपः सत्यं दमः समः श्रद्धा दया तितिक्षा च क्रतवश्च हरेस्तनुः स हि सर्वसुराध्यक्षो ह्यसुरद्विड्गुहाशयः तन्मूला देवताः सर्वाः सेश्वराः स चतुर्मुखाः अयं वै तद्वधोपायो यदृशीणां विहिंसनम्। श्रीशुक उवाच एवं दुर्मन्त्रिभिः कंसः सह सम्मन्त्र्य दुर्मतिः ब्रह्महिंसां हितं मेने कालपाशावृतोऽसुरः सन्दिश्य साधुलोकस्य कदने कदनप्रियान् कामरूपधरान् दिक्षु दानवान् गृहमाविशत्। ते वै रजः प्रकृतयस्तमसा मूढचेतसः सतां विद्वेषमाचेरु रारादागतमृत्यवः आयुः श्रियं यशो धर्मम् लोकानाशिष एव च हन्ति श्रेयांसि सर्वाणि पुंसो महदतिक्रमः। ॐ जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे चतुर्थोऽध्यायः श्रीकृष्णार्पणमस्तु। तू